जय श्रीमन्नारायण। उत्तर अमेरिकायां अर्कन्सा नगरे बेंटनविल क्षेत्रे स्थित श्री रामानुजदास श्रीमन् वेणुगोपाल महोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। द्वितीयोऽध्यायः सांख्ययोगः एकसप्ततितम श्लोकः। विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहंकारः सशान्तिम् अधिगच्छति। ॐ गीताचार्यः श्रीकृष्णपरमात्मा सार्जुनम् अस्मान् सर्वान् ब्रह्मविद्यां शिक्षयति। परमात्मा वदति, अर्जुन प्रशान्तो भवितुं किं कर्तव्यम् इति जानासि वा? मनसि स्थितान् कामान् त्यज। कामान् त्यक्तुम् इदं मया प्राप्तव्यं, तत् मया प्राप्तव्यम् इति एषा कामना निष्कासितव्या। कामनां निवारयितुं स्नेहम् आसक्तिः ममकारं च त्यक्तव्यम्। ममकारं किम्? यदा स्वसमीपे स्थितानि लौकिकवस्तूनि मम मम इति विचारं भवति, तत् ममकारम् इति उच्यते। ममकारं त्यक्तुं प्रथमम् अहंकारं त्यक्तव्यम्। अहमेव मम शरीरः इति भ्रमः अहंकारः भवति। इदानीं प्रशान्तो भवितुम् अहंकारः यत् मूलं भवति तत् त्यक्तव्यम्। अहमेव देहः इत्यस्य अहंकारं यदा त्यजति, वस्तूनि जनाः च मम एव इत्यस्य ममकारात् मुक्तो भविष्यसि। ममकारस्य निवृत्तो यदा भवति, शरीरस्य कृते स्वजनानां कृते च आवश्यकम् इति स्पृहा अपि निवृत्तो भवति। यदा एषा स्पृहा निवृत्ता भवति, तदा एतत् तत् वा अर्जितव्यम् उत दातव्यम् इति कामनापि निवृत्ता भवति। तदैव मनः प्रशान्तं भवति। अहमेव देहः इति मायामुक्तो भवति, तथा शान्तचित्तः भूत्वा प्रशान्तो भविष्यति। एवं भगवान् अस्मान् सर्वान् शान्तचित्तो भवितुं साधनां शिक्षयति। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः अष्टादशे अध्याये पञ्चषष्टिश्लोकात् सप्ततिश्लोकेषु अष्टविषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् अष्टविषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत्, करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा, तपः, यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु।
एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुग्रहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः सशान्तिम् अधिगच्छति। ॐ विहाय कामान् यः सर्वान् पुमान् चरति निःस्पृहः निर्ममो निरहङ्कारः सशान्तिम् अधिगच्छति। ॐ श्रीमन्नारायण, करिष्ये वचनं तव। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण। जय श्रीमन्नारायण। सर्वेभ्यः भक्तेभ्यः एका प्रार्थना। अस्माकं जीवने वयं सदा सपदि प्रतिफलम् इच्छेम। तदर्थम् एकं निमेषं वा दत्त्वा वयं नारायणास्त्रं पठेम। नारायणास्त्रं प्राप्तुम् अन्तर्जाले www.narayanastram.org गत्वा तत्र पञ्चिकायां स्वनाम एवम् ईमेल् सङ्केतं यच्छति चेत् तत्र नारायणास्त्रं पुस्तकरूपेण अर्थात् PDF रूपेण मिलति। तस्मिन् एकः रामायणश्लोकः, गीताश्लोकः एवं विष्णोर्नाम च सन्ति। एतत् त्रयमपि मिलित्वा नारायणास्त्रं कथ्यते। प्रत्येकः श्लोकत्रयाणां विविधसंयोगं प्राप्नोति। यदा प्रत्येकः नारायणास्त्रश्लोकं 24,000 भक्तैः सह पठति अथवा शृणोति तदा सम्पूर्णं रामायणपारायणस्य एकमण्डलं, श्रीमद्भगवद्गीतापारायणस्य 33 मण्डलं, श्रीविष्णुसहस्रनामस्तोत्रस्य 24 मण्डलं च समापनं भवेत्।
प्रतिदिनं यदि एवं क्रियते तर्हि अद्भुत एवं विशेष परिणामः भवति। अतः भवन्तः एवं भवतः कुटुंबजनाः अपि सपदि नारायणास्त्रं प्राप्नुवन्तु इति प्रार्थये। जय श्रीमन्नारायण।